मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दन अंगारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष मृण्ममाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्ची शक्रविष्णूनां मनुष्यानां का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति यः परो धनदो युवा मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दन अंगारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष मृण्ममाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्ची शक्रविष्णूनां मनुष्यानां का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति यः परो धनदो युवा मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो
भूतिदो भूमिनन्दन। अंगारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशिष मृण्ममाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षि तत्क्षणात्। विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला। पुत्रान् देहि धनं देहि त्वामसि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं। महती श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दन। अंगारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशिष मृण्ममाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षि तत्क्षणात्। विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला। पुत्रान् देहि धनं देहि त्वामसि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं। महती श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दन। अंगारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत्
ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष मृण्ममाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षि तत्क्षणात्। विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला। पुत्रान् देहि धनं देहि त्वामसि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष मृण्ममाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षि तत्क्षणात्। विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला। पुत्रान् देहि धनं देहि त्वामसि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्येत
तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष मृण्ममाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दना अङ्गारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष मृण्ममाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दना अङ्गारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशेष
मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन गृहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दना अंगारको यमश्चैव सर्वरोगपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशिष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन गृहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दना अंगारको यमश्चैव सर्वरोगपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशिष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं
रुष्टो हर्षि तत्क्षणात् विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदा स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरा धरात्मजा कुजो भौमो भूतिदो भूमिनन्दना अंगारको यमश्चैव सर्वरोगोपहारका पृष्ठे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्यं धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येत तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सलं त्वां नमामि ममाशिष मृण्ममाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापः नश्यन्तो मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्ची शक्रविष्णूनां मनुष्याणां तु का कथा तेन सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामसि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एवि द्वादशाभिश्लोक्यर्य स्वस्ति च धरासुतं महती श्रियमाप्नोति ह्यः परो धनदो युवा